निर्वाहकानां सर्वेषां च हितदृष्टि अहितदृष्टि परदृष्टि सर्पदृष्टि नेत्रदृष्टि इत्यादि अनेकविधदृष्टिदोष निवृत्तिप्रदायकाय दृष्टिमहागणपतये नमः। गम्भीरफलमालां समर्पयामि नमः स्वाहा। ॐ हरिस्तविषजानां मनसस्थैर्येण अनुसन्धानं कुर्वन् योगान् पुष्पं वेद पुष्पवान् पुष्पवान् भवति गन्धर्वान् पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति। शोभन शोभवान कल्याण देवोत्तमाय देवता सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्ड नायकाय पंचकृत्य परायणाय प्रणवस्वरूपाय सर्वमंगल महागणपतये नमः। पुष्पमालां समर्पयामि नमः स्वाहा। ओम हरिः सर्वकाश्मीकरणं धूपः। ओम हरिः ऊर्ध्वज्वलने सच्चिदुर्गाकाशदेहो दीपः। ओम हरिः यादवज्ञं नैवेद्यम्। ओम हरिः यादवज्ञं नैवेद्यम्। ओम हरिः यादवज्ञं नैवेद्यम्। ओम हरिः यादवज्ञं नैवेद्यम्। ओम अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा। अमृतं भवतु समस्त यादवज्ञं नैवेद्यम्। ॐ हरिः नमः सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वराज्यवश्यकरणाय सर्वजन सर्वस्त्री सर्वपुरुषाकर्षणाय श्रीं ॐ स्वाहा। यादवज्ञं नैवेद्यम्। ॐ हरिः मदक्षरन्ति सिन्धवः माद्रीर्न सन्दोषधीः मधुनक्तमुदोषिमधुमस्वार्थिवसुम्भजः मधुद्यौरस्तुनप्रिता मधुमान् वनस्पतिर्मधुमागमस्तु सूर्यः मार्धीर्घो भवन्तु नः मधु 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 अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा। अमृतं भवतु समस्त यादवज्ञं नैवेद्यम्। ॐ हरिः यादवज्ञं नैवेद्यम्। ॐ हरिः समस्त यादवज्ञं नैवेद्यम्। ॐ हरिः समस्त यादवज्ञं नैवेद्यम्। ॐ ह्रां ह्रीं ॐ सः समस्त यादवज्ञं नैवेद्यम्। सोमाय नमः। ॐ समस्त यादवज्ञं नैवेद्यम्। ह्रां ह्रीं ॐ सः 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 समस्त यादवज्ञं नैवेद्यम्। ह्रां शीं ॐ सः समस्त यादवज्ञं नैवेद्यम्। ह्रां ह्रीं ॐ सः समस्त यादवज्ञं नैवेद्यम्। ह्रीं समस्त यादवज्ञं नैवेद्यम्। समस्त त्रयाणाम् एकीकरणं मूलाधारात् ब्रह्मरन्ध्रात् मूलाधारपर्यन्तं
ॐ गदागदरूपेण प्रदक्षिण्यं ॐ ह्रीं नमस्कारः ॐ ह्रीं शून्यभ्रमादृतानि मज्जनं बलिहरणम् ॐ ह्रीं कर्तव्यम् अकर्तव्यम् औदासीन्यमिति आत्मविलापनं होमः ॐ ह्रीं गुरुपादुकानि मज्जनं परिपूर्णता ध्यानम् ॐ ह्रीं गुरुदेव महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः विषदेवोरोहिणां हृदये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः एवं मुहूर्तत्रयं भावनावरः जीवन्मुक्तो भवति जीवन्मुक्तो भवति जीवन्मुक्तो भवति तस्य साधकस्य गुरुदेवतात्मैक्यसिद्धिः तस्य साधकस्य चिन्तितकार्याणि अयत्रेण सिद्ध्यन्ति भद्रं दधातु ॐ शान्ति शान्ति शान्तिः ॐ नमः सिद्धिविनायकाय सर्वकार्यकर्त्रे सर्वविघ्नप्रशमनाय सर्वराज्यवश्यकरणाय सर्वजने सर्वत्री सर्वपुरुषाकर्षणाय श्रीं ॐ स्वाहा गणपते सर्वभूताय एकनाय विद्यानाथने हृदयाय श्रीवरमूर्तये नमो नमः